श्रीगुरुभ्यो नमः। हरिः ओम्। अथ द्वादशस्तोत्रेषु प्रथमोऽध्यायः। हरिः ओम्। वन्दे वन्द्यं सदानन्दं वासुदेवं निरञ्जनम् इंदिरापतिमाद्यादिवरदेशवरप्रदम् नमामि निखिलाधीश किरीटाघ्रष्टपीठवत हृत्तमशमनेर्काभं श्रीपतेः पादपङ्कजम् जाम्बूनदाम्बराधारं नितम्बं चिन्त्यमीशितुः स्वर्णमञ्जीरसंवीतमारूढं जगदम्भया उदरं चिन्तमीशस्य तनुत्वेऽप्यखिलम्भरं वलित्रयाकितं नित्यम् उपगूढं श्रियेकया स्मरणीयमुरो विष्णोरिन्दिरावासमीशितुः अनन्तमन्तवदिवा भुजयोरन्तरं गतं शङ्खचक्रगदा पद्मधराश्चिन्त्य हरेर्भुजाः पीनवृत्ता जगद्रक्षा केवलोद्योगिनो निशम् सन्ततं चिन्तयेत् कण्ठं भास्वत्कौस्तुभभासकं वैकुण्ठस्याखिला वेदा उत्कीर्यन्ते निशम्यतः स्मरेतयामिनीनाथ सहस्रामितकान्तिमत भवता पापनोदीट्यं श्रीपतेर्मुखपङ्कजम् पूर्णानन्यसुखोद्भासी मन्दस्मितमधीशितुः गोविन्दस्य सदा चिन्त्यं नित्यानन्दपदप्रदं स्मरामि भवसन्तापहानिदामृतसागरं पूर्णानन्दस्य रामस्य सानुरागावलोकनं ध्यायेदजस्रमीशस्य पद्मजादिप्रतीक्षितं भ्रूभङ्गं पारमेष्ट्यादि पददायि विमुक्तिदं सन्ततं चिन्तयेत् अन्तमन्तकाले विशेषतः नैवोदापुरगृणन्तोऽन्तं यद्गुणानामजादयः इति द्वादशस्तोत्रे प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु।